अस्माकं का लघुशब्देन्दु शेखर ग्रंथस्य कारकप्रकरणस्य संबोधने च इति सूत्रस्य क्रमः समागतः। ततः प्राक् पातंजले महाभाष्ये कृतभूरिपरिश्रमः शिवभट्टसुतो धीमान् सती देव्यास्तु गर्भजः याचकानां कल्पतरो ररिकक्षपुतासनात् शृङ्गवेरपुराधीशात् रामतो लब्धजीविकः नत्वा फणीसं नागेशस्तनुतेऽर्थप्रकाशकं मनोरमोमार्ददेहं लघुशब्देन्दु शेखरम्। अस्य ग्रंथस्य संबोधने च इति सूत्रस्य आचार्य भट्टो दीक्षितः वदति वृत्तिम् इह प्रथमा स्यात् तथा च अस्य उदाहरणं हे राम इत्यस्माकं सिद्धांत कौमुदी ग्रंथे उदाहृतम्। अस्य सूत्रस्य द्विपदात्मकत्वं संबोधने इत्यस्माकं सप्तम्यन्तं च इति अव्ययपदं तथा च ज्ञाप्रातिपदिकात् एतस्य अधिकारी अयम् अस्माकं विधिः वर्तते इति कृत्वा प्रातिपदिकात् एतस्य लाभः तथा च सूत्रस्य विवरणं संपन्नं भवति प्रातिपदिकात् संबोधने प्रथमा स्यात्। अत्र प्रातिपदिकात् लिंगपरिमाणवचनमात्रे प्रथमा इत्यता प्रथमा इति अनुवर्तते। तेन अस्ति भवन्ति परा प्रयुज्यमानोऽपि अस्ति इति भाष्यप्रामाण्यात् तत्र अस्ति क्रिया वाचकम् अस्माकं शास्त्रस्य विधिमूलकत्वात् विधेयभूता। अत्र अस्माकं स्यात् विधेयभूता या क्रिया तदवाचकं यत् पदं स्यात् तस्यत्र अध्याहारः आक्षेपः कर्तव्या। तस्मात् अस्य अस्माकं सूत्रस्य सूत्रार्थः च विवरणं वृत्तेः स्वरूपं च प्रातिपदिकात् संबोधने प्रथमा स्यात् इति अस्माकं विवरणं भवति। अत्र प्रथमापदेन प्रथमा इति प्रथमापदेन संज्ञिनां सु औजस एतेषां त्रयाणां प्रत्ययानां तत्र बोधः जायते इति। ततः च इह संबोधने प्रथमा एतस्य तात्पर्यं प्रातिपदिकात् संबोधने प्रथमा स्यात्। प्रथमानां प्रथमा पदबोध्याः एकत्वविवक्षायां
अस्माकं सुभवेत द्वित्वविवक्षायाम् औ बहुत्वविवक्षायां जस् इति चिन्तनीयं। यद्यपि तदपि सौजसमोट् अनेन सूत्रेण एते प्रत्ययाः सिद्धाः, तथापि तत्र नियमकरणाय इदम् अस्माकं सूत्रं प्रवर्तते, शास्त्रं प्रवर्तते। एवम् आयाति। तथा च अस्य शाब्दबोधप्रक्रियादशायां विलक्षणः अस्य सूत्रस्य शाब्दबोधः अस्माकं भवति। किं तावत् अस्य लघुशब्देन्दुशेखरग्रन्थस्य तत्र पंक्ति वर्तते, तत्र वर्तमानात् इत्यर्थः। संबोधने च अस्य अस्माकं विवरणं करोति। कः नागे आचार्य नागेशः तत्र गदति। संबोधने च तत्र वर्तमानात् इत्यर्थः इति विवरणम्। अत्र चिन्तनीयं प्रातिपदिकात् इत्यस्माकं प्रकृतिः प्रथमः अस्माकं प्रत्ययबोधकम् एवञ्च संबोधने इति अस्माकम् अर्थस्य निर्देशः। संबोधने वर्तमानात् प्रातिपदिकात् प्रथमा स्यात् इति अस्य ग्रन्थस्य शेखरग्रन्थस्य तात्पर्यम्। यतो लिखति नागेशः तत्र वर्तमानात्, तत्र नाम संबोधने वर्तमानात् कस्मात् प्रातिपदिकात् प्रथमः स्यात् इति अस्माकं। तथा च न वयम् इमम् अर्थं कल्पयामः। अस्माकं लिखति तत्र चन्द्रकलाकारः संबोधने चेति सूत्रं व्याचष्टे तत्र वर्तमानाद् इति प्रातिपदिकात् इति अधिकारतो लब्धम् इति ग्रन्थः। तर्हि तत्र वर्तमानात् प्रातिपदिकात् प्रथमा स्यात् इति अस्माकं सूत्रस्य सम्प्रति वृत्तिः फलति। अत्र शाब्दबोधप्रक्रियायाम् उपस्थितानां पदजन्य प्रतीतिविषयीभूतानाम् अर्थानां परस्पर संबंध बोधनमेव अस्माकं शाब्दबोधः भवति। इदानीम् अस्माकम् अत्र यः अस्य सूत्रस्य बोधः भविष्यति, तदानीम् अत्र नागेशेन यथा विवरणं कृतं तेन रूपेण तत्र वर्तमानात् प्रातिपदिकात् प्रथमा स्यात् इत्यर्थः। तत्र नाम संबोधने। चिन्तयन्तु संबोधने इत्यत्र या सप्तमी वर्तते तस्य अर्थः वाचकत्वम्। एवञ्च संबोधने तत्संबोधनपदार्थः वाचकत्वसम्बन्धेन प्रातिपदिके विशेषणम्। प्रातिपदिकञ्च अस्माकं स्वानिष्ठ उद्देशतानुरूपित विधेयतावत्वसम्बन्धेन कुत्र अस्माकं विशेषणं, तदानीं प्रथमायां तात्पर्यं प्रथमा पद उपस्थिताः ये अस्माकं सु औ जस् एतेषु अन्यतमेषु
इदम अस्माकं प्रातिपदिकं स्वनिष्ठ उद्देश्यतानुरूपित विधेयता वस्तु संबंधेन विशेषणं। तथा च प्रथमः स्यात् इति यतो हि अकर्मक धातु वर्तते असधातु तदुत्तरयास्माकं तिप्रत्ययः तदर्था अस्माकं कर्ता तस्मिन् तिङर्थकर्तरि प्रथमा च अस्माकं अभेद संबंधेन विशेषणम्। एवंच यह तिङर्थकर्ता वर्तते शाब्दिकानां वैयाकरणानां सर्वशास्त्र प्रमाणिकानां वैयाकरणानां मते धात्वर्थ मुख्य विशेषकः शाब्दबोधः इति रीत्या तिङर्थाया कर्ता तस्य कर्तुः कुत्र किमपेक्ष विशेषणता तस्मिन् तिष्ठति धात्वर्थम अपेक्ष। एतावता कर्तृपदार्थास्माकम् असधात्वर्थ सत्तायां विशेषणं। तथा च अस्य सूत्रस्य सामान्यतया एकः बोधा इदानीं मया उच्यते। संबोधननिष्ठ प्रकारतानुरूपित प्रातिपदिकनिष्ठ प्रकारतानुरूपित प्रथमानिष्ठ प्रकारतानुरूपित तिङर्थकर्थनिष्ठ प्रकारतानुरूपित असधात्वर्थ सत्तानिष्ठा विशेष्यता इति एकः शाब्दबोधः। इति एका अस्माकं विलक्षणा पद्धति वर्तते। तदरीत्या अयम् एकः शाब्दबोधः। परन्तु नागेशस्य मतं किञ्चित् एतस्मात् भिन्नं वर्तते। सा कथयति समानाधिकरण वर्तमान विषयतयोः मध्ये अवच्छेद्य अवच्छेदक भावः भवति इति मतम् अंगीकृत्य लघुसिद्धान्तमञ्जूषायां तेन एकं वचनम् उक्तं यथा परेषाम् अवच्छेद्यवच्छेदक भावः भवति तथैव अस्माकम् इति तत्रत्या लघुसिद्धान्तमञ्जूषायाः इयं पंक्ति। तदरीत्या अत्र बोधः या भविष्यति बोधप्रक्रिया कापि अत्र पुनः विलक्षणा भवति। इदानीम् एकः मया बोधः उक्तः संबोधननिष्ठ प्रकारतानिरूपित प्रातिपदिकनिष्ठ प्रकारतानिरूपित प्रथमानिष्ठ प्रकारतानिरूपित तिङर्थकर्थनिष्ठ प्रकारतानिरूपित असधात्वर्थ विशेष्यता। नागेश कथनरीत्या तो अस्माकं शाब्दबोधः एवं भविष्यति संबोधननिष्ठ प्रकारतानुरूपित अवच्छिन्न प्रातिपदिकनिष्ठ प्रकारतानुरूपित विशेषतावच्छिन्न प्रथमानिष्ठ प्रकारतानुरूपित विशेषतावच्छिन्न तिङर्थकर्थनिष्ठ प्रकारतानुरूपित असधात्वर्थ सत्तानिष्ठा विशेष्यता इति अस्माकम् एकः शाब्दबोधः। अयं यः शाब्दबोधः सः शाब्दबोधः अस्माकं नागेशमतेन आयाति। तथा च संबंधनां योजनां कृत्वा अत्र शाब्दबोधस्य किंचित् स्वरूपम् इदानीं परिष्करणीयं भवति। तदानीम् अस्माकं संबोधन पदार्थः संबोधनं वाचकता संबंधेन प्रातिपदिके विशेषणं प्रातिपदिकं च स्वनिष्ठ उद्देश्यतानुरूपित विधेयतावत्व संबंधेन विशेषणं संक्षेपेण यदि उच्यते तर्हि विधेयतावत्व संबंधेन प्रातिपदिकं प्रथमायां विशेषणं प्रथमा च अस्माकम् अभेद संबंधेन
तिङर्थकर्तरि विशेषणम् एवञ्च तिङर्थकर्ताया वर्तते सच पद अस्माकम् असधात्वर्त इत्यत्र वृत्तितासम्बन्धेन उत वा कर्तितानिरूपकत्वसम्बन्धेन विशेषणम् एवं सम्बन्धं संयोज्य अत्र अस्माकं शाब्दबोधः यः भविष्यति तस्य शाब्दबोधस्य स्वरूपम् इत्थमिदानीं परिवसति वाचकत्वसम्बन्धावच्छिन्न संबोधनत्वावच्छिन्न संबोधननिष्ठाया प्रकारता तत्प्रकारता निरूपित विशेषतावच्छिन्न तत्र प्रातिपदिकत्वावच्छिन्न एवञ्च विधेयता निरूपित संबंधावच्छिन्न प्रातिपदिकनिष्ठ प्रकारता निरूपित प्रथम प्रकारता निरूपिताया प्रथमानिष्ठा विशेषता सह अभेद संबंधावच्छिन्न प्रथमात्वावच्छिन्न विशेषतावच्छिन्न प्रकारता निरूपित तिङर्थ कर्तृत्वावच्छिन्ना विशेषता पुनः तिङर्थकर्तः वृत्तित्वसम्बन्धेन तथा वृत्तित्वसम्बन्धावच्छिन्न तिङर्थकर्तृत्वावच्छिन्न विशेषतावच्छिन्न तिङर्थकर्तनिष्ठप्रकारता निरूपित असधात्परसत्तात्वावच्छिन्न सत्तानिष्ठा विशेषता इति अस्माकम् अस्य सूत्रस्य शाब्दबोधः भवति। अत्र यतोहि कर्तरिप्रत्ययस्थले व्यापारमुख्यविशेषकः शाब्दबोधः नागेशेन अङ्गीक्रियते कर्मप्रत्ययस्थले अस्माकं बोधः आचार्यनागेशेन फलमुख्यविशेषकः शाब्दबोधः तत्र क्रियते। अत्र किमस्ति अस्माकं यथा या पंक्ति वर्तते नागेशेन या पंक्ति लिखिता तत्र वर्तमान इत्यर्थः तद्रीत्या इदानीम् अस्माकं शाब्दबोधः सम्पन्नः। इदानीम् अहम् अत्र किञ्चित् अस्य सूत्रस्य प्रयोजनं ब्रवीमि। इति वदन्ति यतोहि अस्माकं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे सूत्रकारमते मात्रग्रहणं वर्तते। मात्रग्रहणसामर्थ्यात् नागेशरीत्या प्रवृत्तिनिमित्तदाश्रयः अर्थः प्रातिपदिकार्थपदेन गृहीतः। काशिकादिकाराणां मतेन सत्ता प्रातिपदिकार्थः गृहीतः। एवञ्च भट्टोदीक्षितमतेन नियतोपस्थितिकः प्रातिपदिकार्थः अङ्गीकृतः वर्तते। तथापि भवतु नाम अत्र अस्माकम् आचारनागेशरीत्या अत्र प्रवृत्तिनिमित्तदाश्रयस्य संबोधनस्य अधिकस्य भासमानत्वात् प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा अनेन सूत्रेण खलु प्रथमा न सिद्धा। अतः प्रवृत्तिनिमित्तदाश्रय अयात अतिरिक्तः अत्र अस्माकं संबोधनपदार्थः वर्तते इति कृत्वा तेन सूत्रेण अत्र प्रथमा न सिद्धा सूत्रकारमते। अतः अत्र मात्रग्रहण तस्मिन् सूत्रे कृतम्। अतः इदानीम् इदं सूत्रम् आरम्भणीयं संबोधने च इदं सूत्रम् आरम्भणीयम्। अतः इदं सूत्रं यदा आरभ्यते तदानीं किमागच्छति? सूत्रारम्भसामर्थ्यात् यत्र प्रवृत्तिनिमित्तदाश्रय अतिरिक्तः संबोधनपदार्थः भासते तत्रापि अस्माकं प्रथमा भवति संबोधने च सूत्र इति आरम्भसामर्थ्यात् इति अस्य सूत्रस्य प्रयोजनं। मात्रग्रहणसामर्थ्यात् संबोधने खलु प्रथमा न स्यात्। तत्र प्रथमा यथा भवेत् तदर्थ किं करणीयम्? अस्माकं संबोधने च इदं सूत्रम् अत्यन्तम् आवश्यकं वर्तते सूत्रकारमते। परन्तु इदानीं संबोधने वर्तमानात् प्रातिपदिकात् प्रथमा स्यात्। संबोधनं तावत् अस्माकं विशेषणं कुत्र प्रातिपदिके। प्रातिपदिकस्य ज्ञानम् अस्माकं केन कारितं वर्तते?
अर्थवधातुरप्रत्ययः प्रातिपदिकं कृत्तद्धितसमासाश्च इति सूत्राभ्यां प्रातिपदिकस्य ज्ञानं सम्पन्नं। प्रथमायाः सु औजस् इति त्रिकेषु शक्तिः वर्तते इति अस्माकं प्राचीनानां पाणिनेः प्राक्तनानाम् आचार्याणां या संज्ञा तया प्रथमायाः अपि कः अर्थः इति अस्माकं ज्ञातपदार्थः वर्तते, परन्तु क्रियायाः अपि ज्ञानं वर्तते। अत्र संबोधनपदेन कः अर्थः विवक्षितः? नागृहीत विशेषणा बुद्धि विशेषमवगाहते इति अस्माकं सिद्धान्तः दार्शनिकानाम्। अतः अत्र किमस्ति अस्माकं संबोधने प्रातिपदिके विशेषणं खलु। यदि संबोधनस्य ज्ञानं न भवति संबोधनपदार्थः कः इति अस्माकं यदा अस्याः आकाङ्क्षायाः शान्तिः न जायते तावत्पर्यन्तं संबोधनवाचकविशिष्टस्य प्रातिपदिकस्य सम्यक्तया निर्भ्रान्ततया निसन्दिग्धतया शाब्दबोधा न संभवति। अतः न गृहीत विशेषणा बुद्धि विशेषमवगाहते इति रीत्या इदानीम् अस्माकम् आचार्य नागेशः संबोधनपदेन का अर्थः इति भ्रमभङ्गाय कथयति। संबोधनम् अभिमुखीकरणम्। संबोधनपदार्थः कः? अभिमुखीकरणम् अस्ति अस्माकं संबोधनम्। तर्हि संबोधनपदेन का अर्थः विवक्षितः? तदानीम् आगतम् अभिमुखीकरणम्। अभिमुखीकरणं नाम सम्मुखीकरणं। तत्र अभिमुखीकरणशब्दस्य शाब्दिकः बोधः अभिमुखी भवनानुकूलव्यापारः। अभिमुखी भवनानुकूलव्यापारः एके लिखन्ति प्रयोक्ति वचने सादरत्वभवनं संबोधनस्य फलं। प्रयोक्तृ वचने सादरत्वभवनं संबोधनं। कश्चन आकारयति भो देवदत्त एवं सा वदति, तदानीं या श्रोता वर्तते, या संबुद्ध्या वर्तते, या अस्माकं यः संबुद्ध्यः वर्तते, यदि संबोधयित्री वचनं श्रुत्वा मुखादि परिवर्तनं न करोति तावत्पर्यन्तं संबोधयिता जानाति अयं मदीयं वचनं न श्रुतवान्, सः पौनापौन्येन आकारयति, आमन्त्रयति वाक्यं पौनापौन्येन। यदा या श्रोता भवति, संबोध्या भवति, प्रयोक्तृ वचनं श्रुत्वा मुखस्य पराङ्मुखतां सम्पादयति, अभिमुखी भवति, यः संबोधयिता वर्तते तं प्रति, तदानीं संबोधयिता चिन्तयति मदीयं वचनम् अनेन श्रुतम् इति कृत्वा सा चिन्तयति अयं मदीयं वचनम् आदृतवान् वर्तते। अतः संबोधनस्य सादरत्वभवनं कुत्र? प्रयोक्तृवचने। अयमपि अस्माकं संबोधनपदार्थः वर्तते। अत्र इदानीम् आचार्यनागेशेन संबोधनम् अभिमुखीकरणमित्यर्थः कृतः। तथा च अभिमुखीकरणानुकूलव्यापारः अर्थात् अभिमुखी भवनानुकूलव्यापारः अस्माकं संबोधनपदार्थः।
तत्र अभिमुखी भवनमात्रम् अस्माकं संबोधनं तच्च अभिमुखी भवनम् अस्माकं प्रकृत्यर्थेनां प्रातिपदिके अस्माकं विशेषणतया अन्वेति। तादृश संबोधन भवनानुकूलः या व्यापारः संबोधन विभक्त्यंत पद प्रयोगा करणीयः भवति। एवंच तदानीम् अस्माकम् अधिकतया भासते। अतएव अस्माकं शाब्दबोधे संबोधनं विशेषणतया उक्तं वर्तते। तथा च अस्माकम् आचार्य परम प्रमाणभूतः आचार्य भर्तृहरि अत्र किमपि निरूपयति खलु। किं निरूपयति? सिद्धस्य मुखी भावमात्रं संबोधनं विदुः इति वदति। प्राप्ताभिमुख्यो ह्यर्थात्मा क्रियासु विनियुज्यते इति वाक्यपदी ग्रन्थस्य अयं श्लोकः, इयं कारिका। एवंच अस्माकं क्रियासु लिखति विनियुज्यते इत्यनेन क्रिया विनियोग सकल अभिमुखी भावः संबोधनं सूचयति। सिद्धस्य अनेन किं सूचयति? ज्ञातस्य। अतएव अग्रे लिखति अस्माकम् आचार्य नागेशः खलु संबोध्यतावच्छेदकरूपेण संबोध्यस्य सिद्धिं विना तत्त्वासंभवात् अनुवाद्ये एव एषा विभक्तिः इति लघुशब्देन्द्र शेखर ग्रन्थस्य पंक्तिः। ततः प्राक् लिखितं तत्फलं प्रवृत्ति निवृत्ति प्रवृत्तिश्च निवृत्तिश्च इति प्रवृत्ति निवृत्ति इत्यस्माकं भवति। तदानीम् अस्माकं या प्रवृत्ति निवृत्ति तत्फलं चिन्तयन्तु। किं वक्तव्यमासीत्? तत्फले प्रवृत्ति निवृत्ति असत् विशेषानुशासने विशेष विशेषणवाचक पदयोः समान विभक्तन्त नियमः। इदानीं तत्फलम् इति अस्माकं प्रथमायाः एकवचनं, प्रवृत्ति निवृत्ति इति अस्माकं प्रथमायाः द्विवचनं। कथं न तत्र एवं वक्तव्यमासीत् आचार्येण नागेशेन अत्र तत्फले प्रवृत्ति निवृत्ति लिखितं। किं? तत्फलं प्रवृत्ति निवृत्ति इयं पंक्ति वर्तते। किमस्य पंक्तेः किं तात्पर्यं? किं विरुद्धवचनं वर्तते? तत्प्रामाणिकम् अप्रामाणिकं वा? तदानीम् इदानीं यथा वयं ब्रूमः वेदाः प्रमाणम् इत्यत्र हेतुस्तदुद् भवे। अत्र हेतुः समुदिता हेतुः। अत्र यथा एकवचनं वेदाः प्रमाणम् इत्यत्र यथा एकवचनं तदवत् प्रकृतेपि तत्फलं प्रवृत्ति निवृत्ति इत्यत्र यत् तत्फलं वर्तते यथा वेदाः प्रमाणम् अस्य साधुत्वं व्युत्पत्त्यादिग्रन्थे साधितं तयैव रीत्या अत्रापि सर्वोपि सा ग्रन्था यद्यपि अस्माभिः यत्र वक्तुं शक्यते तथापि विस्तरभयात् मया न उच्यते। केवलं संकेतः क्रियते खलु। यथा तत्र वेदाः प्रमाणम् इत्यत्र विरुद्धवचनानामपि साधुत्वं भवति, बहु सम्यक्तया तत् प्रतिपादितं वर्तते। तां रीतिम् अङ्गीकृत्य अत्रापि भवद्भिः समाधिः ध्यातव्या। अतः तत्फलं प्रवृत्ति निवृत्ति। इदानीं
संबोधनस्य फलं प्रवृत्ति निवृत्ति इति अस्माकं वर्तते। तथा च संबोधनम् अभिमुखीकरणम्। अभिमुखीकरणं नाम अभिमुखीभवनानुकूलव्यापारः। तत्र अभिमुखीभवनम् अस्माकं प्रातिपदिके इति विशेषणम्। इदानीम् अभिमुखीभवनं किमस्ति? तदानीं मया यथा अभिमुखीभवनानुकूलव्यापारः अर्थात् स्व उच्चरित शब्दबुद्ध्यः यः अस्माकम् अज्ञातार्थः तदबोधानुकूलव्यापारानुकूलव्यापारः एव अस्माकम् अभिमुखीकरणम्। सोच्चरितः शब्दः तदबोध्यायः कश्चन तादृश यो अज्ञातार्थः तदबोधानुकूलव्यापारानुकूलया व्यापारः स एव अस्माकम् अभिमुखीकरणपदार्थः। संबोध्यः किं करोति? तर्हि संबोध्यः नाम यम् उद्दिश्य आकरणं वयं कुर्मः, आमन्त्रणं वयं कुर्मः, आवाहनं वयं कुर्मः, स एव अस्माकं संबोध्यः खलु उच्यते। एवं संबोध्यः किं करोति? तदानीं स्वव्यापारप्रयोज्यः यादृशार्थबोधानुकूलव्यापारः तदाश्रयः भवति। यथा इदानीम् अस्माकम् आचार्य भट्टोजीदीक्षितेन हे राम इत्युक्तं। संबोधनम् अपि अस्माकं कारकस्य क्रियायाम् अन्वयः। अस्य वाक्यस्य तात्पर्यं हे राम मां पाहि इति। हे राम एतस्य वाक्यस्य तात्पर्यं वदन्ति अस्माकम् आचार्याः। इत्यत्र अज्ञातार्थबोधे प्रकृत्यर्थस्य यतो अस्माकं राम इयं प्रकृति तदुत्तरः संबोधने विभक्ति आगच्छति सः प्रत्यार्थः। तस्मिन् प्रत्यार्थे प्रकृत्यर्थः बोधः प्रत्यार्थः संबोधने लिखितमस्ति, अभिमुखीकरणमस्ति इति कृत्वा वदन्ति तस्मिन् प्रकृत्यर्थस्य यतो हि बोधः राम इत्यत्र तिष्ठति। बोधः गुणः वर्तते, राम द्रव्यं वर्तते, गुणगुणिनोः समवायः। तर्हि गुणः समवायेन नैयायिकरीत्या गुणे गुणी समवेतत्वेन अन्वेति। तथा च इदानीम् अत्र राम यः वर्तते च समवेतत्वसम्बन्धेन बोधे संबोधनस्य यः बोधः अंशः तस्मिन् अंशे राम प्रकृत्यर्थः समवेतत्वसम्बन्धेन अन्वेति। एवञ्च तत्रैव विषयीभूतो अर्थाय अभेदसम्बन्धेन प्रेरणाविषयात्मक यतो हि प्रेरणाविषयीभूतः मतकर्मकं रक्षणमिति वर्तते। तदानीम् अस्माकम् इदानीं यः अस्माकं स्वाचरितबोधः तायः यः वर्तते रामः तस्मिन् बोधे रामः समवेतत्वसम्बन्धेन अस्माकम् अन्वेति। एवञ्च रामसमवेताया बोधः तायद्बोधविषयीभूतो या अर्थः तस्मिन् अर्थे बोधविषयीभूते यः बोधो अर्थः तत्रैव अस्माकं कस्य प्रेरणाविषयीभूतं मतकर्मकं रक्षणम् एतस्य कथयन्ति अन्वयो भवति। एवञ्च किमागच्छति? इदानीम् अस्माकं कः अर्थः सम्भवति? राम मां पाहि रामसमवेतो यः
रामसमवेतः का वर्तते मतकर्मक प्रेरणाविषयैरक्षणाभिन्नः अर्थबोधा रामे बोधा वर्तते। स च बोधा कीदृशः यदा आकारयति रामं ततः प्राक् सा बोधा रामेण न ज्ञातः अतः वदन्ति अयं या बोधा अज्ञातार्थबोधा। तायस अज्ञातार्थबोधा बोधस्य ज्ञापनाय इदानीं संबोधनपदादिप्रयोगः कर्तव्यः। अतः राम मां पाहि अनेन किमागच्छति अस्माकं रामसमवेतो यः बोधः कीदृशः बोधः तस्मिन् बोधे विषयीभूतः खलु पदार्थः कः इत्याकाङ्क्षायाम् आचार्याः वदन्ति तत्र अस्माकं मत कर्म प्रेरणा विषय रक्षणाभिन्नः या अर्थः सा बोधः तदानुकूलया व्यापारानुकूल व्यापारः सा बोधः रामे जायेत रामः बोधानुकूल व्यापारं कुर्यात् एवञ्च रामे बोधानुकूलः व्यापारः जायेत एतादृश व्यापारं करोति संबोधयिता इति कृत्वा अस्माकं संबोधनपदार्थः इदानीं या मया उक्ता सोच्चरित शब्दबोध्यः यो अज्ञातार्थः तद्बोधानुकूल व्यापारानुकूलो व्यापारः इति अभिमुखीकरणं संबोधन शब्दस्य अर्थः। इदानीं रामसमवेतो यः मतकर्म प्रेरणा विषय रक्षणाभिन्नः या अर्थबोधः तदानुकूलः व्यापारा रामनिष्ठः तदानुकूलया व्यापारा संबोधयित्रीनिष्ठः इत्याशब्दप्रयोगरूपः व्यापारः इति राम मां पाहि अनेन वाक्येन शाब्दबोधः जायते। इदानीं तस्य संबोधनस्य द्वे फले भवतः तदेव इदानीं निरूपयति तत्फलं प्रवृत्ति निवृत्ति। इदानीं तत्फलं प्रवृत्ति निवृत्ति। इदानीम् अस्य उदाहरणद्वारा वयं सामान्यतया पाठनवेलायां वयम् एवं पाठयामः देव हे राम यथा कश्चन अस्ति देवदत्तः गच्छन् वर्तते तस्य माता आकारयति आमन्त्रयति आवाहयति भो देवदत्त इति कथयति। तदानीं देवदत्तः शृणोति वाक्यं तदनन्तरं यं देशं गच्छन्नासीत् ततः किञ्चित् क्षणाय निवर्तयति मातृवाक्यं प्रति प्रवृत्तो भवति इति कृत्वा प्रवृत्ति निवृत्ति इति एका पद्धति वर्तते। प्रवृत्ति निवृत्ति एवं रीत्या अत्र प्रवृत्ति निवृत्ति इति एकः पक्षः। अपरः पक्षः अस्माकं चन्द्रकलाटीकारीत्या तु अपरः पक्षः भाति। तेन तत्र प्रवृत्तेः उदाहरणं भिन्नं दत्तमस्ति एवञ्च निवृत्तेः उदाहरणं भिन्नं दत्तं। तद्रीत्या वयं यदि चिन्तयामः तर्हि अस्ति कश्चन विशेषः। एकस्तु अस्माभिः प्रवृत्तिनिवृत्तिविषयकः बोधः उक्तः उदाहरणद्वारा। इदानीं ग्रन्थकारः वदति अपरः टीकाकारः हे देवदत्त तत्र गत्वा जलं ततः आनीयताम् इति वाक्यं वर्तते। हे देवदत्त तत्र गत्वा
जलं ततः आनीयताम् इति एकं वाक्यम्। एतद् प्रवृत्तिमूलकं वाक्यम्। अपरं वाक्यं वदन्ति ते यत्र देवदत्त कथयन्ति भिन्नं वाक्यं तत्र। अतः इदानीं किं वक्तव्यं? देवदत्त तत्र गत्वा जलं ततः आनीयतामिति वाक्यप्रयोगः केन कृतः? मैत्रेण कृतः। कश्चन मैत्रनामकः जनः देवदत्तनामकं पुरुषम् एवं अज्ञापयति, भो देवदत्त तत्र गत्वा जलं ततः आनीयताम् अहं पास्यामि। एवं किमपि तात्पर्यं स्यात् इति मैत्रेयेण कृतः प्रयोगः। तदानीं यः देवदत्त वर्तते तर्हि देवदत्तस्य देवदत्तयः समवेत। देवदत्ते कः समवेत? बोधः। कीदृशः बोधः? प्रेरणाविषयीभूत आनयनाभिन्नार्थबोधः इति अस्माकं किं समवेत वर्तते? देवदत्तसमवेतः वर्तते। सर्वं चिन्तनीयं। यतोहि बोधे समवेतत्वसम्बन्धेन सम्बोधनस्य अन्वयः करणीयः। तथा च तत्र गत्वा कथयति। अतः तद्देशाधिकरणः वर्तते। तत्सादेशः अधिकरणः भविष्यति। अतः तद्देशाधिकरणः गत्वा कथयति। गमनोत्तरकाले आनीयं वर्तते। अतः गमनविशिष्टं जलकर्मक तद्देशापादानक ततः आनेयम्। अतः तद्देशापादानक प्रेरणा विषया आनयनाभिन्न या अर्थबोधः किं समवेतः? देवदत्त समवेतो अयं बोधः। पुनः बोधानुकूलया व्यापारः। अयं बोधः किन्निष्ठः बोधः? नैयायिकरीत्या आत्मनिष्ठबोधः। अस्माकं शाब्दिकानां मते अन्तःकरणनिष्ठबोधः। आत्मबुद्ध्या समेत्यर्थान् मनोयुक्ते विवक्षया इत्यत्र या आत्मबुद्ध्या इत्यत्र या आत्मपदार्थः स च अस्माकं अन्तःकरणपदेन तत्र उच्यते। एवं तत्र अस्माकं इदानीं यः बोधः अन्तःकरणनिष्ठबोधः तदानुकूलः यः व्यापारः बोधः जायेत तर्हि श्रोत्रेण शब्दः यदा श्रूयते तदानीं बोधः जायते। अतः तादृशबोधानुकूलव्यापारः देवदत्तनिष्ठाव्यापारः। सः व्यापारः जायेत। एतादृशः व्यापारः स अस्माकं मैत्रनिष्ठाव्यापारः। अत्र किं भवति? देवदत्तः प्रवृत्तो भवति, देशान्तरा जलादिकम् आनयति। अतः हे देवदत्त तत्र गत्वा जलं ततः आनीयताम्। अनेन वाक्येन किम् इत्याकारकजाबोधः। तदनन्तरं शाब्दबोधो जायते। तदनन्तरं देवदत्तस्य प्रवृत्तिर्भवति। एवम् आगच्छति। पुनः कथयन्ति निवृत्ते उदाहरणं भिन्नं तत्र दीयते आचार्येण। यत्र तु देवदत्त तत्रारण्ये व्याघ्रादिसेविते न गन्तव्यम् इति कथयति। हे देवदत्त तत्रारण्ये व्याघ्रादिसेविते न गन्तव्यम् इति एकं वाक्यं मैत्रेण उक्तं। तर्हि चिन्तयन्तु इदानीं देवदत्ते बोधः वर्तते। पुनः देवदत्तः बोधे कीदृशः बोधः? तदानीं प्रेरणाविषयीभूत तद्देशाधिकरणक गमनाभावाभिन्न अर्थविषयकदेवदत्तसमवेता या बोधः तद्बोधानुकूलः या व्यापारः देवदत्तनिष्ठः व्यापारः तदनुकूलः या व्यापारः अस्माकं या सम्बोधयिता वर्तते तन्निष्ठा व्यापारः इति कृत्वा किं करोति? सः मानसबोधे सति ततः निवर्तते। अतः
एतदस्माकं निवृत्तेः उदाहरणं ते वदन्ति। यतो इदं गमनं मद यतो हि प्रवृत्ति एवं निवृत्ति कुत्र भवति? प्रवृत्तये अस्माकम् आवश्यकता भवति कस्य? इष्टसाधनत्वप्रकारज्ञानस्य कृतिसाध्यत्वप्रकारज्ञानस्य बलवद अनिष्ट अननुबन्धिष्ट साधनत्वप्रकारज्ञानस्य तदैव प्रवृत्तिः भवति। इदं कार्यं मदिष्ट साधनम् एवञ्च इदं कार्यं मत्कृतसाध्यं। यदा कश्चन वदति हे देव दत्त तत्र गत्वा जलम् आनीयतां स कथयति इदं जलानयनं मत्कृतसाध्यम् इदं जलानयनं मत् इष्टं तदा प्रवर्तते, अन्यथा न प्रवर्तते। निवृत्ति कदा जायते? इदं कार्यं मद अनिष्ट साधनं तदा निवृत्ति जायते। कृतिसाध्येपि अनिष्ट साधनत्व प्रकार ज्ञानं जायते, प्रवृत्ति न भवति। बहूनि कार्याणि एतादृशानि सन्ति यानि कार्याणि वयं कर्तुं शक्नुमः तथापि अस्माकं प्रवृत्तिः न जायते, तत्र इष्टसाधनता न वर्तते। कश्चन छात्रः किं करोति? तदानीं पठने तस्य प्रवृत्तिः जायते, एवञ्च भोजनादि एवं तत्र यत् पठनसम्बन्धि यत् कार्यं तत्रैव तस्य इष्टसाधनता वर्तते। अन्यत्र सौकर्येण साध्येपि कार्ये स न चिन्तयति मदीयम् इदम् इष्टसाधनं। कृतिसाध्येपि सः कर्तुं शक्नोति तथापि न करोति। कुतः? तस्य इष्टसाधनत्वप्रकारज्ञानं नास्ति। बहुत्र इष्टसाधनत्वप्रकारज्ञानम् अस्ति, कृतिसाध्यत्वप्रकारज्ञानं नास्ति, तत्रापि प्रवृत्तिर्न जायते। तस्मात् प्रवृत्ति निवृत्ति उभयस्य यद् उदाहरणम् आचार्येण तत्र उक्तं ग्रन्थकारेण तद्रीत्या एवं वयं वक्तुं शक्नुमः। प्रवृत्ति निवृत्तिः युगपदफलं नास्ति, भिन्न भिन्न वाक्ये फलं वर्तते इति एकः पक्षः। पठन पाठन वेलायां यथास्माभिः अर्थः श्रुतः परम्परया तद्रीत्या तु यदा कश्चन वदति भो देवदत्त आगच्छ तदानीं यतः देवदत्त गच्छति तस्मात् देशात् किञ्चित् निवर्तते एवञ्च प्रयुक्तिवचन सादरत्वभवनाय प्रवर्तते इति कृत्वा प्रवृत्ति निवृत्ति जायते इति वयं पाठयामः। तथैव इदानीम् उभयमपि मया प्रतिपादितं तत् फलं प्रवृत्ति निवृत्ति। इदानीं चिन्तनीयम् इदं सम्बोधनं कुत्र भवति? सम्बोधनं कुत्र अस्माकं सम्बोधनं जायते? तदानीम् एते वदन्ति ज्ञाते वा अज्ञाते वा कुत्र आवाहनं भवति लोके यं वयं जानीमः न सर्वत्र भवति खलु। येन रूपेण जानीमः तेनैव रूपेण वयम् आकारयामः। यथा कश्चन रिक्शाचालकः वर्तते, रिक्शाचालकस्य नाम या वर्तते अस्माकं यात्री स न जानाति, गमनकर्ता न जानाति, लोके यात्री उच्यते तद्वत् मया इदानीम् उक्तं। या अस्माकं वर्तते गन्ता सः न जानाति, तस्य रिक्शाचालकस्य नाम न जानाति, तथापि आकारयति तं पुरुषं। कथम् आकारयति? भो रिक्शाचालक अत्र आगच्छ। इदमपि न वदन्ति केचन तु भो रिक्शा भो रिक्शा भो रिक्शा एवमपि वदन्ति। अतः येन रूपेण ज्ञातं रिक्शात्वेन ज्ञातं रिक्शाचालकत्वेन ज्ञातं तस्य तात्पर्य रिक्शाचालक एव। यथा देवदत्तः तस्य एकदेशः दत्तः देवः उभयस्यापि प्रयोगो भवति विना प्रत्ययं पूर्वोत्तरपदलोपो वक्तव्यः इति वार्तिकरीत्या। इदानीम् अस्माकं रिक्शाचालकस्य एकदेशः रिक्शा तेन रूपेणापि लोके व्यवहारः दृश्यते। अतः इदानीं रिक्शाचालकत्वेन ज्ञाते, अतएव रिक्शाचालकत्वेन वयं
आकारयामः। ब्राह्मणत्वेन ज्ञाते तर्हि हे ब्राह्मणे ब्राह्मण अनेन रूपेण एव आकारयामः। येन रूपेण जानीमः तेनैव रूपेण संबोधनं भवति। अतएव एते अस्माकम् आचार्याः भट्टनागेशाः वदन्ति गदन्ति संबोध्यतावच्छेदकरूपेण संबोध्यस्य सिद्धिं विना। संबोध्यः यथा उदाहरणरूपेण ब्रवीमि, हे देवदत्त, अथवा अत्र उदाहरणं दत्तं, हे राम मां पाहि। अत्र संबोध्यः रामः, संबोध्यता रामे, संबोध्यतावच्छेदकं रामत्वम्। तेन रूपेण संबोध्यतावच्छेदकरूपेण संबोध्यस्य सिद्धिं, अत्र सिद्धिं नाम ज्ञातं विना। सिद्धि अत्र ज्ञात पदार्थस्य बोधिका, अर्थात संबोध्यस्य संबोध्यतावच्छेदकरूपेण सिद्धिं विना नाम ज्ञानं विना ज्ञातं विना तत्त्वासंभवात्। तत्त्वन्नाम संबोधनं, संबोधनस्य असंभवात्, तत्त्वासंभवात्। अतेन रूपेण संबोध्यत्वासंभवात्। संबोधनं न भवितुमर्हति, संबोध्यत्वासंभवात्। अतः एतेन किमागच्छति? ज्ञातं सत् एव अस्माकं संबोधनं भवति, अज्ञातं सत् संबोधनं न भवति। अतः अत्र किं करणीयं? तेन किमागतं? यद् ज्ञातं तदेव उद्देश्यं भवति। अतः वदन्ति संबोध्यस्य उद्देश्यत्वम् अर्थः इदमेव तत्र बीजम्, इदमेव तत्र कारणम् इति कथयन्ति। तदेव वदन्ति तादृशसंबोधनमन् तदेव कथयन्ति सिद्धिं विना तत्त्वासंभवात् संबोध्यत्वासंभवात्। अतः वदन्ति अनुवाद्येषा एव विभक्ति। अनुवाद्येषा विभक्ति। अनुवाद्ये, अनुवादयितुं योग्यः अनुवाद्यः, तस्मिन् अनुवाद्ये उद्देश्येत्यर्थः। भवन्तः जानन्ति, यथा देवदत्तः गच्छति, कश्चन वदति अस्य अनुवादः करणीयः, तर्हि अनुवादशब्देन को अर्थः विवक्षितः? अनुवादे चरणानाम् इदं सूत्रं भवद्भिः द्रष्टव्यम्। तत्र आचार्य भट्टोजीदीक्षितः लिखति अनुवादे चरणानाम् अस्मिन् सूत्रे। इदं सूत्रं द्वन्द्वप्रकरणे वर्तते सिद्धान्तकौमुदीरीत्या। तत्र लिखति सिद्धस्य उपन्यासः अनुवादः, सिद्धस्य उपन्यासः अनुवादः। यथा रामा गच्छति संस्कृतभाषायाम्, अयं पदार्थः सिद्धः, तस्यैव शब्दान्तरेण कथ्यते राम जाता है। अतः सिद्धस्य उपन्यासः इति अनुवादः इति आचार्येण श्रीमता भट्टोजीदीक्षितेन अनुवादे चरणानाम् इत्यस्मिन् सूत्रे लिखितं वर्तते। तर्हि सिद्धस्य, अतएव सिद्धिं विना, सिद्धिन्नाम ज्ञातं विना एतावता किमागतं? सिद्धस्य उपन्यासः। पूर्वं या ज्ञातः तस्यैव शब्दप्रयोगद्वारा अस्माभिः किं क्रियते? उपन्यासः क्रियते, कथ्यते, गद्यते, प्रतिपाद्यते। अतएव कहते अनुवाद्येषा एव विभक्तिः। अनुवाद्ये एव अतएव आगतम् ज्ञातमेव उद्देश्यं भवति, अज्ञातम् उद्देश्यं न भवति। अतः ज्ञातमेव उद्देश्यं भवति। अतः कथयन्ति लोके सिद्धं हि लोके उद्देश्यं भवति, साध्यम् उद्देश्यं न भवति। कथयन्ति लोके सिद्धमेव उद्देश्यं भवति। तस्मात् इयं या अस्माकं संबोधन विभक्ति भवति सा कुत्र भवति? इयं संबोधन विभक्ति अनुवादिका भविष्यति। अनुवाद्येषा विभक्तिः, संबोधन विभक्ति अनुवाद्या विभक्ति भवति। एवञ्च किमुद्देश्य किं विधीयते?
अस्याः विभक्तेः कुत्रान्वयः किमुद्दिश्य इयं विधीयते तदे अग्रे लिखन्ति विधेयभूत अतएव विधेयभूतक्रियायामेव एतदर्थ अन्वयः उद्देश्यतया। अतएव नाम किं वर्तते अनुवाद्य विषयत्वादेव अनुवाद विषयः जातः तस्मात् विधेयभूता अस्माकं वर्तते क्रिया तस्यां क्रियायाम् उद्देश्यतया संबोधनस्य अन्वयो जायते एतावता संबोधनपि क्रियायाम् अन्वयति क्रियान्वयत्वं कारकत्वं क्रियाजनकत्वं कारकत्वं यद्यपि कारक अधिकार इदं सूत्रं न पठितं संबोधने च सूत्रं कारके इति सूत्रस्य अधिकारे न वर्तते तथापि इदानीं कारकप्रकरणे आचार्य भट्टकोजीतेन लिखितं कारकप्रकरणेव इति मत्वा नागेशेन विवरणं कृतं कारके अधिकारे न पठितं वर्तते अतः क्रियायाम् अन्वितत्वात् एतस्यापि कारकत्वम् इति मनसि निधाय इति लिखन्ति अतएव विधेयभूतक्रियायामेव एतदर्थ अन्वयः उद्देश्यतया। अतः परम् अस्माकं समयः सम्पन्नः पुनः यदा अवसरः आगच्छति सप्ताहायां तदानीम् अहम् इतः अग्रे वक्ष्यामि। अतः इदानीम् अस्माकं संबोधने च अस्य सूत्रस्य सर्वैः सूत्रभिः यद् शाब्दबोधः श्रुतः अवश्यमेव अहं तान् प्रति निवेदयामि। अयं शाब्दबोधः अवश्यमेव भवद्भिः विचारणीयः अङ्गीकरणीयः यथामति चिन्तनीयः। यतोहि प्रायः अस्माकं वैयाकरणेषु मध्ये शाब्दबोधस्य एवं प्रक्रिया न दृश्यते। अतः शाब्दबोधे अवश्यमेव सर्वैः ध्यानं देयम् इत्युक्त्वा विरमामि।